जय गुरु। अद्योहम श्री श्री ठाकुर अनुकूलचंद्र वर्यैहि श्री श्री गणेश भगवतां विषये आलोचनां किंचित् वक्तुम् इच्छामि। श्री गणेश पूजनं प्रसंगे श्री श्री ठाकुर अनुकूलचंद्र वर्याः वदन्ति, गणेश पूजनं नाम गणपतीनां च अधिपतीनां च पूजनं अस्ति, अर्थात् गणान् ये पालयन्ति सः एव गणेशः इति कथ्यन्ते। एवं च मूषकः श्री गणेशानां वाहनः, किमर्थम् इत्युक्ते मूषकप्रवृत्तियुक्ताः ये मनुष्याः सन्ति तान् नियन्त्रणाधीनं करणम् अस्ति। गणपतिः कथम् उच्यते वा भविष्यति यदि मूषकप्रवृत्तियुक्तान् मनुष्यान् नियन्त्रणं कर्तुं न शक्नोति, तर्हि एतादृशान् देवताः पूजयित्वा वयं तेषाम् आशीर्वादान् अर्जयामः। जय गुरुः।